भो भो भव्या शृणुत वचनं प्रस्तुतं सर्वमेतत् ये यात्रायां त्रिभुवन गुरुराहता भक्तिभाज तेषां शान्ति भवतु भवतामर्हदादिप्रभावा आरोग्य श्रीधृतिमतिकरे क्लेशवेद्वंस हेतु भो भो भव्यलोका इह हि भरते रावत विदेह संभावना समस्त तीर्थकृता जन्मन्यासन प्रकम्पान्तर्म विधिना विज्ञाय सोधर्माधिपते सुदोषा घण्टाचलानन्तरं सकल सुरासुरेन्द्रे सा समागत्य सविनय मरद भट्टारकं गृहीत्वा गत्वा कनकादिशृङ्गे विहित जन्माभिषेक शान्तिमुद्घोषयति यथा ततोऽहं कृतानुकार्मिति कृत्वा महाजनो येन गतः स पन्था इति भव्यजने ससमित्ये स्नात्र पीठे स्नात्र विदाय शान्तिमुद्घोषयामि तत्पूजा यात्रा स्नात्रादि महोत्सवानन्तरमिति कृत्वा कण दत्त्वा निशम्यन्तां निशम्यन्तां स्वाहा। ॐ पुण्यहां पुण्यहां प्रियन्तां प्रियन्तां भगवन्तो अरहन्ता सर्वज्ञा सर्वदर्शना स्त्रीलोकनाथा स्त्रीलोकमहिता स्त्रीलोकपूज्या स्त्रीलोकेश्वरा स्त्रीलोकगोतकरा। ॐ ऋषभ अजित संभव अभिनंदन सुमति पद्म प्रभ सुपार्श्व चंद्र प्रभ सुविधि शीतल श्रेयांस वासुपूज्य विमल अनंत धर्म शांति कुंतु अर मल्लि मुनि सुव्रत नमि नेमि पार्श्ववर्धमानन्ता जिनः शान्तः शान्तिकरा भवन्तु स्वाहा। ॐ मुनियो मुनि प्रवरा रिपु विजय दुर्भक्ष कान्तारेषु दुर्ग मार्गेषु रक्षन्तु वो नित्यं स्वाहा। ॐ ह्रीं श्रीधति मति कीर्तकान्ति बुद्धि लक्ष्मी मेधा विद्या साधन प्रवेश निवेशनेषु सुग्रहति नामानु जयन्तु ते जिनेन्द्रा। ॐ रोहिणी प्रज्ञप्ति व्रज शृंखला व्रजाकुशी अप्रतिचक्र पुरुषदत्ता काली महाकाली गौरी गंधारी सर्वस्त्र महाज्वाला मानवी विरोटिया अचुक्ता मानसी महामानसी षोडश विद्या देव्यो रक्षन्तु वो नित्यं स्वाहा। ॐ आचार्योपाध्याय प्रभुते चातुर्वर्णस्य श्री श्रमण संघस्य शान्तिर्भवतु तुष्टिर्भवतु पुष्टिर्भवतु। ॐ ग्रहश्चंद्र सूर्यंगारक बुध बृहस्पति शुक्र शनेश्वर राहु केतु सहिता सलोकपाला सोम यम वरुण कुबेर वासवादित्य स्कंद विनायकोपेता ये चान्येऽपि ग्राम नगर क्षेत्र देवता दयस्ते सर्वे प्रियन्तां प्रियन्ताम् अक्षीण कोश कोष्ठागारा नरपतयश्च भवन्तु स्वाहा। ॐ पुत्र मित्र भातृ कलत्र सुहत्र स्वजन संबंधी बंधु वर्ग सहिता नित्यं चामोद प्रमोदकारिणः अस्मिश्च भूमंडल आयतन निवासी साधु साध्वी। श्रावक श्राविकाणां रोगो परसग व्याधि दुःख दुर्भक्ष दुर्मनस्योपशमनाय शान्तिर्भवतु। ॐ तुष्टि पुष्टि रुद्धि वृद्धि मांगलोत्सवा सदा पादुर्भातानि पापानि साम्यन्तु दुरितानि शत्रव परागमुखा भवन्तु स्वाहा। श्रीमते शान्तिनाथाय नमः शान्ति विदायिने त्रैलोक्य समराधीश मुकुटाभ्यचतान्द्रे। शान्तिः शान्तिकर श्रीमान शान्ति दिशतु मे गुरु शान्तिरेव सदा तेषां येषां शान्तिग्रहे ग्रहे। उन्मृष्ट रिष्ट दुष्ट ग्रह गति तु स्वपन्दोन्मितादि हित संपन्नां ग्रहणं जयति शान्ते। श्री संग जगत जनपद राजदीप राजसनिवेशानां गोष्ठिपुरमुख्यानां व्याहरणे व्याहरे शान्तिम्। श्री श्रमण संघस्य शान्तिर्भवतु। श्री जनपदानां शान्तिर्भवतु। श्री राजाधिपानां शान्तिर्भवतु। श्री राजसनिवेशानां शान्तिर्भवतु। श्री गोष्ठिकानां शान्तिर्भवतु। श्री पौरमुख्यानां शान्तिर्भवतु। श्री पौरजनस्य शान्तिर्भवतु। श्री ब्रह्मलोकस्य शान्तिर्भवतु। ॐ स्वाहा। ॐ स्वाहा। ॐ श्री पार्श्वनाथाय स्वाहा। एषां शान्ति यात्रा प्रतिष्ठा स्नात्राधवासनेषु शान्ति कलशं गृहीत्वा कुंकुम चंदन कर्पूरा गरु धूप वास कुसुमांजलि समेत स्नात्र चतुष्टिकायां श्री संघ समेत सूचि सूचि वपु पुष्प वस्त्र चंदनाभरणालंकृत पुष्प माला कंठे कृत्वा शान्तिमुद्घोषयित्वा शान्ति पानीयं मस्तके दातव्यमिति। नृत्यं ति नृत्यं मणिपुष्पवर्षं सृजन्ति गायन्ति च मङ्गलानि स्तोत्राणि गोत्राणि पठन्ति मन्त्राण कल्याण बाजो हि जिनाभिषेके। शिवमस्तु सर्वजगत परहित निरता भवन्तु भूतगणा दोषाः प्रयान्तु नाशं सर्वत्र सुखी भवतु लोकः। अहं तित्तयर माया शिवा देवी तुमनयर निवासिनी। अमः शिवं तुमः शिवं अशिवो वशं शिवं भवतु स्वाहा। उपसर्गाक्षयं यान्ति छिन्नते विघ्नवलय मनः प्रसन्नतामेति पूज्यमाने जिनेश्वरे। सर्वमङ्गलमङ्गल्यं सर्वकल्याणकारणं प्रधानं सर्वधर्माणं जैनं जयति शासनं जैनं जयति शासनम्।